श्रीरामरक्षास्तोत्रम्। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता। अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान्कीलकम्। श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्र जपे विनियोगः। ध्यायेदाजानुबाहुं धतशरधनुषं बद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदल स्पर्धिनेत्रं प्रसन्नं। वामाङ्कारुणसीतामुखकमल मिल्ललोचनं नीरदाभं नानालङ्कारदीप्तं दधमुरुजटा मण्डलं रामचन्द्रं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं। जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं। सासितोणधनुर्बाण पाणिं नखन्तचरान्तकं। सौलील्या जगत्त्रातु माविर्भूतमजं विभुं। रामरक्षां पठे प्राज्ञः आपग्नि सर्वकामदां। शिरो मे राघवः पातु फालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति। घ्राणं पातु मक्त्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजो भग्रेशकार्मुकः। करो सीतापतिः पातु हृदयं दामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिं जामवरदाश्रियः। सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः। उरुरघुत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृति पठेत्। सौचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणच्छद्रचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्द्यति। जगज्जत्रेकमन्त्रेण रामनामाभिरक्षितं। यः कण्ठे धारयेत् तस्य करस्थः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा सप्रे राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुधो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम्। अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः। करुणो रूपसम्पन्नो सुकुमारो महाबलो। पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरो। फलमूलासिनो दान्तो तापसो ब्रह्मचारिणो। पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो। शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां। रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमो। आतसज्जधनुषा विषु स्पर्शा वक्षासु निषङ्गसङ्गिनो। रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सनन्दः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथानस्य रामः पातु स लक्ष्मणः। रामो दाशरथिः सूरो लक्ष्मणानुचरो बली। काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपे नित्यं मद्भक्तः हृदयान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं। स्तुवन्ति नामभिर्दिव्येन ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापति सुन्दरं।
काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्ध्यं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमु रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽम्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितोणधनुर्बाण पाणिं नखन्तचरान्तकं सौलील्या जगत्त्रातु माविर्भूतमजं विभुं। रामरक्षां पठे प्राज्ञः आपग्नि सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मक्त्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजो भग्रेशकार्मुकः। करो सीतापतिः पातु हृदयं दामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिं जामवृदाश्रियः। सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः। उरुरघुत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सौचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणच्छद्रचारिणः न दृष्टमपि सक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्द्यति। जगज्जत्रेकमन्त्रेण रामनामाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा सप्रे राम रक्षामि मां हरः तथा लिखितवान् प्रातः
प्रबुधो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः करुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरो फलमूलासिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमो आतसज्जधनुषा विषु स्पर्शा वक्षासु निषङ्गसङ्गिनो रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सनन्दः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथानस्य रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तः सर्दयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्येन ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिसुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्ध्यं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुध्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमु रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽम्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितोणधनुर्बाण पाणिं नखन्तचरान्तकं सौलील्या जगत्त्रातु माविर्भूतमजं विभुं रामरक्षां पठे प्राज्ञः आपग्नि सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्मजः
कौसल्येयो दृशो पातु विश्वामित्र प्रियः श्रुति घ्राणं पातु मक्त्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कंठं भरतवन्दितः स्कन्धो दिव्यायुधः पातु भुजो भग्रेशकार्मुकः करो सीतापतिः पातु हृदयं दामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जामवृदाश्रियः सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः उरुरघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्ष्यां यः सुकृती पठेत् सौचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिणच्छद्रचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्द्यति जगज्जत्रेकमन्त्रेण रामनामाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सप्रे राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुधो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिराम स्त्रीलोकानां रामः श्रीमान् सनः प्रभुः करुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरो फलमूलासिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमो आतसज्जधनुषा विषु स्पर्शा वक्षासु निषङ्गसङ्गिनो रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सनन्दः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथानस्य रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तः सर्दयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्येन ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिसुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्ध्यं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं
वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुध्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमु रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽम्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं। जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं। सासितोणधनुर्बाण पाणिं नखन्तचरान्तकं। सौलील्या जगत्त्रातु माविर्भूतमजं विभुं। रामरक्षां पठे प्राज्ञः आपग्नि सर्वकामदां। शिरो मे राघवः पातु फालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति। घ्राणं पातु मक्त्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजो भग्रेशकार्मुकः। करो सीतापतिः पातु हृदयं दामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिं जामवृदाश्रियः। सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः। उरु रघुत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। सौचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणच्छद्रचारिणः न दृष्टमपि सक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्द्यति। जगज्जत्रेकमन्त्रेण रामनामाभिरक्षितं। यः कण्ठे धारयेत् तस्य करस्थः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा सप्रे राम रक्षामि मां हरः। तथा लिखितवान् प्रातः प्रबुधो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम्। अभिराम स्त्रीलोकानां रामः श्रीमान् सनः प्रभुः। करुणो रूपसम्पन्नो सुकुमारो महाबलो। पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरो। फलमूलासिनो दान्तो तापसो ब्रह्मचारिणो। पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो। शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मताम्। रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमो। आतसज्जधनुषा विषु स्पर्शा वक्षासु निषङ्गसङ्गिनो। रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सनन्दः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथानस्य रामः पातु स लक्ष्मणः। रामो दाशरथिः सूरो लक्ष्मणानुचरो बली। काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपे नित्यं मद्भक्तः हृदयान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः।
रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्येन ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिसुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्ध्यं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुध्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमु रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामस्य दासोऽम्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासितोणधनुर्बाण पाणिं नखन्तचरान्तकं सौलील्या जगत्त्रातु माविर्भूतमजं विभुं। रामरक्षां पठे प्राज्ञः आपग्नि सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मक्त्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धो दिव्यायुधः पातु भुजो भग्रेशकार्मुकः। करो सीतापतिः पातु हृदयं दामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिं जामवरदाश्रियः। सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः। उरु रघुत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्ष्यां यः सुकृती पठेत् सौचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणच्छद्रचारिणः न दृष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्द्यति। जगज्जत्रेकमन्त्रेण रामनामाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थः सर्वसिद्धयः। वज्रपञ्जरनामेदं
यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा सप्रे राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुधो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिराम स्त्रीलोकानां रामः श्रीमान् सनः प्रभुः करुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरो फलमूलासिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमो आतसज्जधनुषा विषु स्पर्शा वक्षासु निषङ्गसङ्गिनो रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सनन्दः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथानस्य रामः पातु स लक्ष्मणः रामो दाशरथिः सूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तः सर्दयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्येन ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिसुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्ध्यं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुथमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुध्य कविता शाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमु रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽम्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्री बुधकौशिक मुनि विरचितं श्रीरामरक्षा स्तोत्रं सम्पूर्णम्।